श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहदस्तरितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमते रामानुजाय नमः। श्रियः कान्तो वरगुणगणैकास्पदवपुः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजलदृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्वेदान्तदीपे चतुर्थे फलाध्याये चतुर्थे फलाध्याये चतुर्थः मुक्तिपादः। तत्र षष्ठम् अधिकरणम् अन्तिमं चरमं च अथवा चरमात् पूर्वतनम् अधिकरणं जगद्व्यापारवर्जाधिकरणम्। जगद्व्यापारवर्जं प्रकरणात् असन्निहितत्वाच्च प्रत्यक्षोपदेशादिति चेन्नाधिकारिकमण्डलस्थोक्तेः विकारावर्ति च तथा हि स्थितिमाह दर्शयतश्चैवं प्रत्यक्षानुमाने भोगमात्रसाम्यलिङ्गाच्च इति पञ्चसूत्रात्मकम् इदं जगद्व्यापारवर्जाधिकरणम्। अत्र भगवदसाधारणधर्माः ये वर्तन्ते जगत् सृष्टिस्थितिकर्तृत्वरूपेण विद्यमानम् एवञ्च विष्णुपत्नीत्वादिकं तत्सर्वञ्च विहाय लक्ष्मीपतित्वादिकं श्रियःपतित्वम् इत्येवं रूपेण उच्यमानं लक्ष्मीपतित्वादिकं तत्सर्वं विहाय अन्यत् समानता एव मुक्तेषु भवति। तदेव सत्यकामः, सत्यकंसङ्कल्पः, विरजः, विमृत्युः, विशोकः, विजिघत्सः इत्यादिना उपपादितमपि इति इदम् अर्थतत्त्वम् अस्मिन् अधिकरणे निर्धार्य प्रतिपादयति। तदादौ अस्य अधिकरणस्य पारायणं किं मुक्तस्य भोगः निखिलहेयप्रत्यनीककल्याणैकतान् सकलेतरविलक्षणानवधिकातिशयानन्दमहाविभूतिरूपवरब्रह्मानुभव एव उत जगत्सृष्ट्यादिजगन्नियमनरूपलीलापि इति संशयः। निरञ्जनः परमं साम्यमुपैति इत्यादिश्रुतेः जगन्नियमनरूपलीलापि इति पूर्वः पक्षः। प्राद्धान्तस्तु यतो वा इमानि भूतानि जायन्ते सदेव सौम्येदमग्रासीत् ब्रह्म वा इदमेक एवाग्रासीत् आत्मा वा इदमेक एवाग्रासीत् एको ह वै नारायण आसीन्न ब्रह्मानेशानः इत्यादिषु परं ब्रह्म प्रकृत्यैव जगद्व्यापारः श्रूयते। तत्र प्रकरणे न मुक्तस्य सन्निधिरप्यस्ति। अतः जगन्नियमनधुरूपधुरावर्जं सोष्णुते सर्वान् कामान् सह ब्रह्मणा विपश्चिता स एको ब्रह्मण आनन्दः श्रोत्रियस्य चाकामः तस्य इति अनवधिकाधियब्रह्मानन्दब्रह्मानुभवे मुक्तस्य साम्यं ब्रह्म हि स्वयं परस्य च स्वस्य परस्य च अनुभूयमानम् अविशेषेण अनवधिकातिशयानन्दं भवति।
आनन्दस्वरूपत्वाविशेषात् सूत्रमविव्याख्यातम् प्रत्यक्षोपदेशादिजेन्नाधिकारिकमण्डलस्थोक्तेः प्रत्यक्षं श्रुतिः तस्य सर्वेषु लोकेषु कामचारो भवति इमान् लोकान् कामान्नीकामरूप्यनुसञ्चरन् इत्यादि श्रुत्या मुक्तस्य जगद्व्यापारोपदेशात् सोऽपि इति चेत् न आधिकारिकमण्डलस्थोक्तेः आधिकारिकाः परमपुरुषेण लोकनियमनाधिकारे नियुक्ताः हिरण्यगर्भादयः मण्डलानि तेषां लोकाः तत्स्थभोगेषु मुक्तस्य यदि इच्छा वर्तते तत्र यथा कामं परमपुरुषानुग्रहेण वर्तमानः तत्रस्थान् भोगान् भुङ्क्ते इति तथा श्रुत्या उक्तेः कामान्नी कामचारो भवति इति हि श्रूयते न नियुङ्क्ते इति ननु उत्पत्त्यादिविकारवर्तिहेयमिष्यः अत्यल्पश्च कथं मुक्तस्य भोगो भवति यदि इच्छा सर्वेषु लोकेषु कामचार उच्यते इत्यत्राह विकारवर्ति च तथा हि स्थितिमाह च शब्दः अवधारणे उत्पत्त्यादिविकारेषु न वर्तते इति विकारवर्तिपरं ब्रह्मैव निर्धूतनिखिलविकारम् निखिलहेयप्रत्यनीककल्याणैकदानन्दिरतिशयानन्दं परं ब्रह्म परब्रह्म सविभूतिसकलकल्याणगुणं मुक्तस्य भोग्यं तद्विभूत्यन्तर्गतत्वेन विकारवर्तिनां लोकानामपि उक्तभोग्यत्वं तथा हि परस्मिन् ब्रह्मणि मुक्तस्य अनुभवितृत्वेन स्थितिमाह श्रुतिः यदा ह्येवैष एतस्मिन् दृश्येनात्म्ये निरुक्ते निलयने भयं प्रतिष्ठां विन्दते अथ सो भयं गतो भवति रसो वै सः रसगह्येवायल्लब्ध्वानन्दी भवति ब्रह्मनिष्ठो ब्रह्मैव लब्ध्वानन्दी भवति इत्यर्थः ब्रह्म हि निरतिशयकल्याणगुणानन्तगुणकम् अनन्तमहाविभूति च तत्र सविभूतिकब्रह्मानुभवाय विभूत्येकदेशभूतलोकेषु सच्चरतः तत्र कामचारो भवतीति उच्यते दर्शयतश्च इमं प्रत्यक्षानुमाने उत्पत्त्यादिजगन्नियमनं परस्यैव मुक्तस्य तु परब्रह्मानुभव एव भोगः इति उक्तमर्थं प्रत्यक्षानुमाने श्रुतिस्मृति दर्शयतः तस्माद्वा एतस्मादात्मनः आकाशः सम्भूतः एषास्माद्वातः पवते एतस्य वाक्षरस्य प्रशासने गार्ग्यसूर्याचन्द्रमसो विधुतौ तिष्ठतः इत्यादिका श्रुतिः स्मृतिरपि अहं सर्वस्य प्रभवः अहं सर्वस्य जगतः प्रभवः प्रयस्तथा विष्टभ्याहमिदं गृह्यं एकांशेन स्थितो जगत् मत्तः सर्वं प्रवर्तते सोऽभिध्याय शरीरात् स्वात् शिसृक्षुर्विविधाः प्रजाः प्रशासितारं सर्वेषाम् इत्यादिका परविषया अथ अकाय अकामयमानो यो कामनिष्कामः आप्तकामः आत्मकामः इत्यादिका श्रुतिः स्मृतिरपि प्रियो हि ज्ञानिनोत्यर्थमहं स मम प्रियः आस्थितस्य हि युक्तात्मा मामेवानुत्तमां गतिं वासुदेवः सर्वविधमहात्मा सुदुर्लभः माञ्चयो व्यभिचारेण भोक्भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च इत्यादिका मुक्तिविषया भोगमात्रसाम्यलिङ्गाच्च सोष्णुते सर्वान् कामान् सह ब्रह्मणा विपश्चिता इति मुक्तस्य ब्रह्मानुभवभोगमात्रवचनात् ब्रह्मसाम्यलिङ्गाच्च जगद्व्यापारवर्जम् इति निश्चीयते
यदि नियन्तृत्वं परस्यैव तर्हि स्वतन्त्रत्वेन मुक्तं परः कदाचित् पुनरावर्तयिष्यति इत्याशङ्क्याः। अनावृत्तिशब्दादनावृत्तिशब्दात् अस्य मुक्तस्य अनावृत्तिशब्दादवगम्यते। यथा यतो वा इमानि भूतानि जायन्ते सोऽकामयत बहुस्यां प्रजायेयेति यः पृथिवीमन्तरो यमयति य आत्मानमन्तरो यमयति इति शब्दात् परमपुरुषस्य स्रष्टृत्वं नियन्तृत्वं च अवगम्यते। तथा एतेन प्रतिपद्यमाना इमं मानवमावर्तन्नावर्तन्ते सखल्वेवं वर्तयन्यावदायुषं ब्रह्मलोकमभिसम्पद्यते न च पुनरावर्तते। मामुपेत्य तु कौन्तेय पुनर्जन्म दुःखालयमशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमाङ्गताः। आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते। इदं विज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यथन्ति च इति शब्दादेव एनं कदाचिदपि न आवर्तयतीत्यवगम्यते। सूत्रावृत्तिस्तु शास्त्रपरिसमाप्तिं द्योतयतीति सर्वं समञ्जसम्। सूत्रावृत्तिस्तु शास्त्रपरिसमाप्तिं द्योतयतीति सर्वं समञ्जसम् इति जगद्व्यापारवर्जाधिकरणम्। श्रीमते रामानुजाय नमः। अत्र मुक्तात्मा परमपुरुषेण परमात्मना सह सर्वथा समानः परं ब्रह्म साम्यम् एतस्मिन् उच्यते। परन्तु जगद्व्यापारवर्जम् इदं परमं साम्यं परमपुरुषेण सह परमं साम्यं वर्तते। परन्तु जगद्व्यापारः नाम जगत्सृष्टिस्थितिलयकर्तृत्वम् अथवा जगन्नियन्तृत्वम् एवं लक्ष्मीपतित्वम् इत्यादि वर्जम् एतत् इति परमं साम्यम् इत्याकारकम् एतादृशे अर्थे एव भवति इति अत्र अस्मिन् अधिकरणे संसाध्य दर्शयति। जगद्व्यापारवर्जं तत् कथं ज्ञायते यत् प्रकरणात् असन्निहितत्वाच्च इति कारणद्वयं तत्र दर्शयति, हेतुद्वयं तत्र दर्शयति। तत्र आदौ संशयस्य आकारः मुक्तस्य भोगः अस्ति। केन सह? परमपुरुषेण सह। स च भोगः परब्रह्मानुभवः एव। कस्य? परमपुरुषस्य अनुभवः। महाविभूतिभूतस्य परं ब्रह्मतत्त्वस्य अनुभवः मुक्तस्य भोगः। स च परं ब्रह्म परमपुरुषः अनवधिकातिशय गुणगणः विलक्षण अनवधिकातिशय आनन्दमहाविभूतिः। अनवधिकातिशय आनन्दः स च आनन्दः तस्य परमपुरुषस्य तस्य अवधिरेव नास्ति। आनन्दस्य अवधिः का? आनन्दस्य यः अतिशयः वर्तते तादृश अतिशयस्यापि अवधिः नास्ति। अतः अनवधिकातिशय आनन्दः सः। तादृश आनन्दस्वरूपः सः परमपुरुषः। आनन्दविभूतिमान् सः परमपुरुषः परमात्मा परं ब्रह्म। तस्य एषः अनुभवं प्राप्नोति। स च परमपुरुषः सकल इतरविलक्षणः
इतरत् नाम चेतनरूपेण विद्यमानः अयं जीवः एवञ्च अचेतनरूपेण विद्यमानं जडवस्तु नाम चिदचित् विलक्षणः स्वापेक्षया यः भिन्नः जीवः स्वापेक्षया च यः भिन्नः जडः प्रपञ्चः ताभ्यां द्वाभ्यामपि चिदचिद्भ्याम् अयं विलक्षणः एवम् अनवधिकातिशय अनन्तकल्याणगुणगणः हेयप्रत्यनीकः अपि एकोऽपि दोषः नास्ति। अतः हेयप्रत्यनीकत्वं कल्याणगुणाकरत्वम् इत्याकारकं यत् चिह्नद्वयं वर्तते तादृशचिह्नद्वयविशिष्टः एषः परमपुरुषः आनन्दस्वरूपः तस्य अनुभवः एव एतस्य जीवस्य कृते मोक्षलोके भोगः। अतः मुक्तस्य अयं भोगः ब्रह्मानुभवः एव अथवा उत जगत्सृष्ट्यादि जगन्नियमनादिरूप लीलापि भवति। परमपुरुषः आनन्दस्वरूपः आनन्देन भवति भूत्वा सः जगत्सृष्टिस्थितिनियमनादिकमपि करोति। यदि परमपुरुषेण सह परमं साम्यं तर्हि तद्वत् एषः आनन्दस्वरूपः अपि भवति आनन्दभागपि भवति। तेन सह जगत्सृष्टिस्थितिनियमनकर्तापि भवति। अतः तत्कार्यमपि तत्साम्यमपि एतस्मिन् मुक्ते जीवे वर्तते उत न इति संशयः। केवलं परब्रह्मानुभवः अथवा नियमनरूपक्रियलीला अपि इत्येवं रूपेण तत्र संशयः। तदानीं जगं नियमनरूपलीला अपि भवत्येव इति पूर्वः पक्षः। किमर्थं परमं साम्यम् उक्तं निरञ्जनः परमं साम्यमुपैति इत्येवं रूपेण उक्तत्वात् परमसाम्यता तदानीमेव भवति तदीय सकलगुणेष्वपि समानता भवेत्। एवञ्च जगद्व्यापारेपि एतस्य कृते समानता भवेत्। सोऽपि परमात्मा लीलया एव जगद्व्यापारं करोति। एवञ्च एषोऽपि मुक्तः लीलया आनन्देनैव जगद्व्यापारमपि करोति तदानीमेव समानता भवति। अतः जगद्व्यापारवर्जन् न भवति जगद्व्यापारसहितमेव एतस्य कृते परमपुरुषेण परमात्मना सह साम्यता समानता इत्येवं रूपेण पूर्वपक्षे प्राप्ते उच्यते। राद्धान्तस्तु किमिति जगद्व्यापारवर्जम् एतत् साम्यं मुक्तस्य कथम् इति चेत् प्रकरणात् असन्निहितत्वाच्च। प्रकरणं पश्यन्तु परमपुरुषस्य स्वरूपप्रतिपादनवेलायां सः परमात्मा जगत्सृष्टिस्थितिलयादिकं करोति। यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत् प्रयन्त्यभिसंविशन्ति इत्यनेन तस्य सृष्टिस्थितिलयकर्तृत्वम् उच्यते। न केवलं तावदेव आत्मा वा इदमेक एव अग्रे आसीत्। अयम् आत्मा परमात्मा परब्रह्म पुरुषोत्तमः भगवान् सर्वात्मकः एक एव सृष्टेः आदौ आसीदिति वदति। यदि परमसाम्यता जीवेन सह मुक्तात्मना सह तदानीम् आदौ एषः एक एव न जीवोऽपि आसीदिति सः परमात्मा सद्वितीयः स्यात्। परन्तु एक एव इति वदति। अग्रे एक एव आसीदित्येवं रूपेण स्पष्टरूपेण उपादनं करोति। न केवलं तावदेव एको ह वै नारायण आसीदित्यन्यत्रापि सः एकः नारायणः एव सजीवः नारायणः न मुक्तात्मादिसहितः नित्यमुक्तादिसहितः नारायणः न एक एव सृष्टौ आदौ आसीत् स एव नारायणः इत्येवं रूपेणापि श्रुतिः गायति। आत्मा वा इदमेक एव अग्र आसीत्
ब्रह्म वा इदमेक एव अग्रे आसीत् आत्मा कः ब्रह्म ब्रह्म कः नारायणः सः एक एव आसीत् इत्येवं रूपेण श्रुतिः एव उपपादयति अतः परं ब्रह्मैव परं ब्रह्म प्रकृत्यैव तत्र तमुद्दिश्यैव तत्र जगद्व्यापारः श्रूयते यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति इत्यादिना तत्र कुत्रापि प्रकरणे मुक्तस्य उपपादनं नास्ति सन्निधिर्नास्ति प्रकरणमेव परमपुरुषस्य प्रकरणे परमपुरुषः एक एव भवति इति वदति मुक्तस्य तु तत्र प्रकरणे उपपादनमेव नास्ति अतः असन्निहितत्वाच्च बन्नि ಒಳಗಡೆ ಒಳ್ಳೆ ವರ್ಷ वातते गुणम् असन्निहितत्वाच्च तत्र सोष्णुते तत्र प्रकरणे प्रकृत्यैव जगद्व्यापारः श्रूयते सन्निधिः सोष्णुते सर्वान् कामान् तत्र वदति मुक्तस्य सन्निधिर्नास्ति तावदेव न जगन्नियमनरूपधुरावर्जम् इत्यपि तद् ज्ञायते जगन्नियमनरूपधुरा तदैश्वर्यं तद्विहाय अन्यत् सर्वमेव तत्र उच्यते तदेव तत्र सोष्णुते सर्वान् कामान् ब्रह्मणा विपश्चिता इत्यत्रापि उच्यते सः ब्रह्मणा विपश्चिता सर्वान् कामान् अश्नुते इत्येवं रूपेण उपपादयति तत् किं विहाय इति चेत् जगन्नियमनं विहाय स एकः ब्रह्मण आनन्दः तस्य एकस्य यः आनन्दः वर्तते स च आनन्दः परमपुरुषः आनन्दः सः आनन्दः तेन आनन्देन समः अपरः आनन्दः नास्ति तदपेक्षया अतिशायितः आनन्दः अपि नास्ति तदेव उपपादयति श्रोत्रियस्य अकामहतस्य कामहतः न भवेत् कामेन यः हतः नास्ति नाम अकामहतः कामेन हतः न भवति इच्छादिना सः आहतः नास्ति नाम तेन प्रेरितः न भवति पूर्णरूपेण कामादिकं परित्यज्य विद्यमानः यः श्रोत्रियः ब्राह्मणः वर्तते तस्य यः आनन्दः वर्तते परमपुरुषविषयकः आनन्दः तत्तादृशः आनन्दः ब्रह्मणः आनन्दः इति तस्य आनन्दः अनवधिकातिशयानन्दब्रह्मानुभवे तादृश आनन्दः यो वर्तते सः मुक्तस्यापि वर्तते अतः मुक्तस्य परमपुरुषस्य आनन्देन सह समानता एव तत्र उच्यते साम्यमेव उच्यते नाम परमपुरुषस्य गुणेन सह समानता उच्यते सत्यकामत्वं सत्यकल्पसङ्कल्पत्वं विजरत्वं विभर्तृत्वं विशोकत्वम् इत्यादि गुणैः एव समानता न तु जगद्व्यापारेण सह समानता इत्यभिप्रायः ब्रह्म हि स्वस्य परस्य च अनुभूयमानम् अविशेषेण अनवधिकाधियानन्दं भवति ब्रह्म कीदृशमिति चेत् तत् आनन्दस्वरूपं स्वतः स्वयं स्वस्य आनन्दस्य अनुभवं करोति अन्येभ्यः अपि स्वीयम् आनन्दम् अनुभावयति अतः तदानन्दम् इत्याकारकं यद्वर्तते तत् निरतिशयान आनन्दम् इत्येवं रूपेण अनवधिकातिशय आनन्दं भवति तत्तादृशमेव आनन्दस्वरूपत्वं तस्मिन् भवति परमपुरुषे भवति तादृश आनन्दस्वरूपत्वं मुक्तेपि भवति अतः मुक्तः यथा परमपुरुषः अनवधिकाधियानन्दस्वरूपभाग् तथा एषः अपि अनवधिकाधियानन्दस्वरूपभाग् भवति इति तत्स्वरूपत्व विशेषादेव तत् उपपाद्यते अतः वदति जगद्व्यापारवर्जम् एव एतद्भवति प्रकरणात् भवति एवञ्च असन्निहितत्वाच्च तस्मिन् मुक्तस्य जीवस्य परमपुरुषस्य प्रकरणे एतस्य मुक्तस्य सान्निध्यमपि नास्ति उपपादनमपि नास्ति परमपुरुषस्यैव स्वरूपं स्पष्टरूपेण उपपादयति इत्यभिप्रायः प्रत्यक्षोपदेशादि चेत् नाधिकारिकमण्डलस्थोक्तेः उच्यते खलु श्रुतिरेव प्रत्यक्षरूपेण वदति अतः प्रत्यक्षश्रुतिः एव तत्र प्रमाणरूपेण वर्तते
किमिति वर्तते तस्य सर्वेषु लोकेषु कामचारो भवति तस्य नाम मुक्तस्य सर्वेषु लोकेषु इन्द्रादिलोकेषु सप्तलोकेषु अतलवितलादिषु भूत एवञ्च भूर्भुवस्वरादिषु चतुर्दशलोकेष्वपि तत्कृते कामचारः भवति इच्छया यदा कदापि सः तत्तल्लोकं गन्तुं शक्नोति अथवा तत्तल्लोकं स्वान्तिकमपि आनेतुं शक्नोति स्वसमीपमेव आनाय्य तत्तल्लोके एषः विहर्तुं शक्नोति इत्येवं रूपेण उपपादयति खलु श्रुतिः प्रत्यक्षरूपेण इमान् लोकान् कामान्नि कामरूप्यनुसञ्चरन् यद् इमान् लोकान् कामन् यथा कामं तत्तल्लोकं सः सृष्ट्वा तल्लोके भवति नाम सत्यलोके पितृलोकमपि आनेतुं शक्नोति पितृलोके सत्यलोकमपि आनेतुं शक्नोति सः स्वयं तल्लोके भवितुमर्हति केवलम् एकस्मिन्नेव लोकेन चतुर्दशलोकेष्वपि भिन्नभिन्नरूपेणापि स्वयं तत्र भूत्वा तत्रत्यम् आनन्दादिकं भोगादिकं एषः अनुभोक्तुं शक्नोति अतः कामरूपी भूत्वा यथेच्छं स्वरूपम् अवाप्य अनुसञ्चरणं कृत्वा एषः भोगादिकम् अवाप्तुं शक्नोति इत्येवं रूपेणैव खलु श्रुतिः स्पष्टरूपेण उपपादयति अतः कामरूपता यथेच्छं स्वरूपप्राप्तिः यथा परमपुरुषस्य परमात्मनः भवति तथा मुक्तस्यापि भवत्येव खलु तदेव खलु श्रुतिः उपपादयति प्रत्यक्षरूपेणैव श्रुतिः उपदिशति खलु अतः इत्यादिश्रुत्या मुक्तस्य जगद्व्यापारोपदेशः जगत् सृजति खलु सः तल्लोके एतल्लोकमिति जगत्सृष्टिः एव खलु अभूत् अतः जगद्व्यापारः भवत्येव नियमनं भवत्येव खलु इति चेत् सोऽपि इति चेत् न आधिकारिकमण्डलस्थोक्तेः आधिकारिकाः परमपुरुषस्य अधिकारेण तत्तन्मण्डले एते कर्तुं शक्नुवन्ति परन्तु एते मण्डलमेव नूतनं स्रष्टुं न शक्नुवन्ति यथा परमपुरुषः अण्डकोटिब्रह्माण्डनायकः अण्डादिकं सृजति अण्ड अन्तर्वर्तित्वेन रूपेण एते किमपि कर्तुं शक्नुवन्ति यथा कामम् अण्ड अन्तर्वर्तित्वेन रूपेण भिन्नभिन्नस्वरूपादिकम् एते सृष्ट्वा तत्र भवितुम् अर्हन्ति परन्तु अण्डसृष्टिमेव एते तु कर्तुं न पारयन्ति किमर्थमिति चेत् एतेषां कृते मण्डलस्थ अधिकारः एव दत्तः यथा सूर्यमण्डले विद्यमानः सूर्यः तन्नियमनार्थनियुक्तः तत्र सर्वत्रापि सः नियमनं कर्तुं प्रभवति सत्यलोके विद्यमानः सः चतुर्मुखब्रह्मा तल्लोकान्तर्भूतत्वेन रूपेण अधिकारप्राप्तं तदीयमण्डलस्य लोकस्य नियमनादिकं कर्तुं शक्नोति तद्वत् इत्यभिप्रायेण वदति आधिकारिकाः अधिकारेण प्राप्ताः केन परमपुरुषेण लोकनियमन अधिकारे नियुक्ताः एते हिरण्यगर्भादयः चतुर्मुखब्रह्मादयः मण्डलानि तेषां लोकाः तत्स्थभोगेषु तत्स्थभोगः इति चेत् तल्लोके स्थितः भोगः तत्लोके विद्यमानः भोगः तत्रैव मुक्तस्य यदि इच्छा वर्तते तत्र यथा कामं सः परमपुरुषस्य अनुग्रहेण भोक्तुं शक्नोति तत्रापि परमपुरुषस्य पतित्वं तु अस्त्येव तं विहाय अन्यः कोऽपि एतस्य कृते अधिकारी भवितुं नार्हति पतिः भवितुं नार्हति अतः परमपुरुष अनुग्रहेण वर्तमानाः तत्स्थान् भोगान् तत्तल्लोके विद्यमानान् भोगान् एते एषः मुक्तः भुङ्क्ते इति तथा श्रुत्युक्तेः तदेव श्रुतिः वदति तस्य सर्वेषु लोकेषु कामचारो भवति इमान् लोकान् कामान्नि कामरूप्यनुसञ्चरन् इत्यादि श्रुत्या उक्तेः कामान्नि कामचारो भवति इति हि श्रूयते न नियुङ्क्ते तत्तल्लोकस्य नियोजनं येषः न करोति तत्तल्लोके स्वरूपं भिन्नभिन्नरूपेणापि अवाप्य भिन्नभिन्नभोगादिकमपि सृष्ट्वा सः भोक्तुमर्हति इत्यभिप्रायः ननु सर्जनं करोति इति चेत् विकारं प्राप्नोति इत्येव अर्थः खलु विकारस्य कृते कारणम् एषः भवत्येव खलु अतः पुनः आक्षेपं करोति
ननु उत्पत्त्यादि विकारवर्ति हेयमिष्टः अत्यल्पश्च कथं मुक्तस्य भोगो भवति यदिच्छातः सर्वेषु लोकेषु कामचारो उच्यते इत्यत्राह विकारवर्ति च तथा हि स्थितिमाह। पश्यन्तु, एषः भोगं प्राप्नोति, विकारवर्ति भोगं प्राप्नोति इत्येवं रूपेण वदति। विकारवर्ति भोगः इति चेत् अल्पः भोगः, अल्पः भोगः एतस्य मुक्तस्य कृते कथम्? एतस्य कृते भोगः तु अनवधिकातिशयभोगः एव खलु भवेत्। अतः स्पष्टयति अत्यल्पश्च कथं मुक्तस्य भोगो भवति यदिच्छातः सर्वेषु लोकेषु कामचारो भवति। तस्य इच्छातः सर्वेषु लोकेषु सः स्व इच्छानुगुणं कामनानुगुणं सः सञ्चरणं कर्तुं शक्नोति इत्येवं रूपेण भवति खलु। तर्हि वदति विकारवर्ति च तथा हि स्थितिमाह। विकारवर्ति एव तस्य भोगः इत्यर्थः। यत् निर्विकारवर्तिभोगः नास्ति इत्यभिप्रायः। उत्पत्त्यादिविकारेषु न वर्तते विकार अवृत्ति इत्यर्थः। विकार अवृत्ति एव उत्पत्त्यादिविकारेषु न वर्तते इति विकारावर्ति। विकारावर्ति इत्येव तत् विकारवर्ति इति नास्ति। विकारावर्ति च तथा हि स्थितिमाह। विकारावर्ति उत्पत्त्यादिविकारेषु न वर्तते एषः। उत्पत्त्यादिकं कर्तुम् उत्पत्त्यादिकं न प्राप्नोति एषः। अतः विकार अवर्ति एषः इत्यर्थः। तत्तादृशपरं ब्रह्म यथा परमपुरुषः विकारमेव न प्राप्नोति, एषः विकारं न आप्नोति, अतः विकारे न वर्तते। अतः विकार अवर्ति इत्येवं रूपेण विकारेषु न वर्तते इति विकारावर्ति। निर्धूतनिखिलविकारं निखिलहेयप्रत्यनीककल्याणैकदानं निरतिशयानन्दं परं ब्रह्म सविभूति सकलकल्याणगुणगणं मुक्तस्य भोग्यं तद्विभूत्यन्तर्गतत्वेन विकारवर्तिनां लोकानामपि मुक्तभोग्यत्वं तथा हि परस्मिन् ब्रह्मणि मुक्तस्य अनुभवितृत्वेन स्थितिमाह श्रुतिः। श्रुतिः विकारावर्ति स्थितिं दर्शयति। यत् दर्शयति अत्र निर्धूतनिखिलविकारं निखिलहेकप्रत्यनीककल्याणैकतानं निरतिशयं परं ब्रह्म अनुभवति। तत्तु पूर्वमेव उक्तं। तस्य विभूतिः नाम लीलाविभूतिः एवञ्च नित्यविभूतिः। तदुभयमपि एषः भुङ्क्ते, भोगं कर्तुं शक्नोति। गुणगणः सकलकल्याणगुणगणः यथा परमपुरुषः अनन्तकल्याणगुणगणः तथा एषः मुक्तोपि परमं साम्यमापन्नः। अतः मुक्तः तत्समानः। तद्भोग्यं परमपुरुषभोग्यं यद्वर्तते तदेषोपि भुङ्क्ते। तद्विभूत्यन्तर्गतत्वेन नाम परमपुरुषस्य विभूतिः या वर्तते लीलाविभूतिः नित्यविभूतिः तदन्तर्गतत्वेन रूपेण विकारवर्तिनां लोकानामपि तदन्तर्वर्तित्वेन रूपेण एतत् सर्वेषामपि लोकानाम् एषः भोगं प्राप्नोति नाम अनुभवं प्राप्नोति इत्यर्थः। तदेव तद्दर्शयति। सविभूतिकब्रह्मानुभवाय तद्दर्शयति मुक्तं तथा हि परस्मिन् ब्रह्मणि मुक्तस्य अनुभवितृत्वेन रूपेण स्थितिमाह। मुक्तस्य अनुभवितृत्वं वर्तते कुत्र? परमपुरुषे। परमपुरुषस्य अनुभवं करोति, अतः परमपुरुषे अनुभविता एषः भवति। अनुभवितृत्वेन रूपेण परमपुरुषेपि एषः तिष्ठति। एवं परमपुरुषलोकेपि भवति, तल्लोकस्यापि अनुभवं प्राप्नोति। एवं रूपेण अस्य स्थितिम् एव श्रुतिः उपपादयति। यदा ह्येवैष एतस्मिन् दृश्येनात्म्ये निरुक्ते निलयने अभयं प्रतिष्ठां विन्दते। यदा अस्मिन् परमपुरुषे एषः मुक्तः पूर्णरूपेण लीनो भवति, अनुभवितृत्वेन रूपेण स्थानं प्राप्नोति, नाम तमेव अनुभवन् भवति। तदनन्तरं तु तस्य कृते भयमेव नास्ति, सर्वदा अभयमेव। अथ सः
मुक्तः अभयङ्गतः भवति, भयात् दूरङ्गतः भवति, भयरहितः भवति, प्राप्ताभयः भवति, अथ सो अभयङ्गतो भवति। तादृशरूपेण स्थितिः एव रसस्वरूपस्थितिः। यतोहि सः परमपुरुषः रसस्वरूपः नाम भोगस्वरूपः इत्यर्थः। तदेव वदति रसो वै सः रसग्रह्येवायं लब्ध्वा आनन्दी भवति। निरतिशयकल्याण आनन्दभाग् भवति इत्यर्थः। निरतिशयकल्याण अनन्तगुणकम् अनन्तमहाविभूति च परं ब्रह्म वर्तते। तं प्राप्य सविभूतिकब्रह्मानुभवाय विभूत्येकदेशभूतलोकेषु सञ्चरतः। विभूतेः एकदेशभूतः लोकः, तत्र सञ्चारं करोति। सा नित्यविभूतिः वा भवेत्, लीलाविभूतिः वा भवेत्, तत्र सञ्चलनं कर्तुं यशः पूर्णरूपेण परमपुरुषेण प्राप्ताधिकारः भवति, कामचारो भवति। तत्र एतस्य कृते कामचारो भवति इत्यर्थः। तदेव अत्र उपपादितम् इत्यभिप्रायः। तत्र स्थितिमपि आह, तथा हि स्थितिमाह, तथैव एतस्य मुक्तस्य तत्तल्लोके स्थितिम् आह, परमपुरुषलोके स्थितिम् आह। दर्शयतश्चैवं प्रत्यक्षानुमाने। प्रत्यक्षम् अनुमानम्, अनुमानं नाम स्मृतिः, प्रत्यक्षं नाम श्रुतिः। तदेव श्रुतिः स्मृतिः इति उभयमपि तदेव दर्शयति। एतस्य परमपुरुष जगद्व्यापारवर्जमेव एतस्य इति। कुत्र मुक्तस्य परब्रह्मानुभव एव भोगः इति। मुक्तस्य परब्रह्मानुभवरूपः भोगः जगद्व्यापारवर्जभोगः इति श्रुतिरपि वक्ति स्मृतिरपि वक्ति। प्रत्यक्षानुमाने श्रुतिस्मृति एव दर्शयतः, श्रुतिप्रमाणं दर्शयति। तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः। एतस्मात् परमपुरुषात् एव सम्पूर्णस्य जगतः सृष्टिः नाम आकाशः, आकाशात् वायुः, वायोरग्निः, अग्नेरापः इत्येवं रूपेण अण्डकोटिब्रह्माण्डस्य सृष्टिः परमपुरुषस्य परस्तादेव इति। न केवलं तावदेव, एतस्मिन् लोके विद्यमानाः सर्वेपि तद्भीत्या एव स्वीयकार्ये प्रवृत्ताः भवन्ति। तदेव दर्शयति। न केवलं वयम्, एते वायुवग्न्यादयः अपि भीषास्मात् पातः पवते, भीषोदेति सूर्यः इत्यादिना एतस्य वा अक्षरस्य प्रशासने कार्ये सूर्याचन्द्रमसौ विधृतौ तिष्ठतः। परमपुरुषस्य प्रशासनेन भीत्या एव इमौ द्वावपि पूर्वपश्चिमदेशेषु किञ्चिदपि कम्पनं विहाय स्थिररूपेण द्वावपि सूर्याचन्द्रमसौ तिष्ठतः इत्यपि उपपादयति। अहं सर्वस्य प्रभवः इत्येव स्मृतिरपि गायति। अहम् इत्येतत् परमपुरुषः एव सर्वस्य उत्पत्तिकारणभूतः। अहमेव सर्वस्य प्रभवः प्रलयः। एवञ्च जगत्सृष्टिस्थितिलयादिषु सर्वत्रापि ममैव कर्तृत्वं, परमपुरुषस्यैव कर्तृत्वम् इति श्रुतिरपि वक्ति स्मृतिरपि वक्ति। तत्रैव गीतायां विष्टभ्याहमिदं कृत्स्नम् एकांशेन स्थितो जगत्। अहं तु सम्पूर्णस्य प्रपञ्चस्य उत्पत्तिकारणरूपेण विद्यमानः। मया सृष्टे जगति एकस्मिन्नेव अंशे एषा पृथिवी भवति। नाम तत्तु लीलाविभूतिः। एष तु सा तु लीला नित्यविभूतिः। नित्यविभूत्यपेक्षया तु एकांशरूपेण विद्यमाना एषा विभूतिः लीलाविभूतिः। अतः एकांशेन स्थितो जगत्। अहं सर्वस्य प्रभवः, अहं सर्वस्य प्रलयः इत्यपि उपपादयति। मत्तः सर्वं प्रवर्तते, मत्परस्तादेव एतस्य प्रपञ्चस्य प्रवृत्तिरेव भवति इत्यपि उपपादयति। सोऽभिध्याय शरीरात् स्वात् सिसृक्षुः विविधाः प्रजाः। सः स्वयम् अभिध्याय अभितः ध्यानं कृत्वा सम्यक् रूपेण विचिन्त्य अस्माकं सर्वेषां
पूर्वापराधिकं निखिलमपि सम्यक् विचिन्त्य अस्माकं सृष्ट्यादिकं विविधानां प्रजानामपि भिन्नभिन्नस्थानेषु भिन्नभिन्नलोकेषु भिन्नभिन्ननगरेषु ग्रामादिषु अपि परमपुरुषः परमात्मा सृजति। सृसृक्षुः विविधाः प्रजाः स्रष्टुमिच्छन्नपि सः सृष्टिं करोति इत्यर्थः। एवञ्च सृष्टानां च एतेषां प्रजानां सर्वेषां च प्रशासनमपि प्रकर्षेण शासनमपि नियमनमपि एषः एव करोति। अतः सर्वेषां प्रशासितारम् इत्येवं रूपेण मनुस्मृतिः अपि उपपादयति इत्यभिप्रायः। एवं अथ अकामयमानो यो कामः निष्कामः आप्तकामः आत्मकामः इति एषः कामनारहितवान्। एतस्य कृते कामना एव नास्ति। किमर्थं कामना नास्ति चेत् यद्यद् कामादिकम् अवाप्तव्यं तत्सर्वम् अवाप्तम्। आप्तकामः अतः अकामयमानः, आप्तकामः अतः कामना एव नास्ति। अभावात् निर्गतः कामः यस्मात् सः निष्कामः भवति। निष्कामः एषः केवलम् आत्मनि एव विद्यमानः, स्वस्मिन्नेव विद्यमानः आत्मक्रीडः आत्मरतिः। अतः अयम् आत्मारामः आत्मकामः इत्येवं रूपेण श्रुतिरेव उपपादयति। एवञ्च प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः इत्यपि गीतायाम् उपपादयति। एवं रूपेण यः जानाति तमेव परमात्मा प्रियं ज्ञानिनं मनुते। आस्थितः हि युक्तात्मा मामेवानुत्तमां गतिम्। एतादृशज्ञानस्वरूपः यो वर्तते सः युक्तात्मा मां प्राप्नोति। मां प्राप्नोति इति चेत् मत्प्राप्तिः एव अनुत्तमा गतिः इत्यभिप्रायः। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। एतस्य स्वरूपं कीदृशं भवति चेत् परमपुरुषं विहाय अन्यः कोऽपि एतस्य मनसि भवत्येव न। सर्वं वासुदेवः इत्येवं रूपेण भवति। अतः सर्वं वासुदेवः इत्येवं रूपेण विद्यमानः यः महात्मा वर्तते सः सुदुर्लभः। सः साधारणप्रयत्नेन अस्मत्कृते प्राप्तो न भवति इत्यभिप्रायः। सः किमर्थं सुदुर्लभः इति चेत् सः मां विहाय अन्यस्य कस्यापि चिन्तनं न करोति। माञ्च यो अव्यभिचारेण भक्तियोगेन सेवते मामेव परमपुरुषमेव अव्यभिचरितभक्त्या उपासनं करोति इत्यभिप्रायः। सः एव भक्तः, स एव परमपुरुषे लीनः इत्यर्थः। स गुणान् समैतीत्यैतान् ब्रह्मभूयाय कल्पते। सः सर्वदा मामेव चिन्तयति, अतः मद्गुणकः भवति। परे ब्रह्मणि विद्यमानाः ये गुणाः वर्तन्ते ते एव भूयः अधिकांशेन एतस्मिन् भवति। अतः एषः भक्तः परमपुरुषगुणसमानः भवति। तदेव उपपादितं ब्रह्मभूयाय कल्पते इत्येवं रूपेण इति। ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य अव्ययस्य च अहं ब्रह्मणः प्रतिष्ठा शाश्वतस्य च धर्मस्य सुखस्य एकान्तिकस्य च न मत्तः सर्वं मयि इत्येवं रूपेण भवति। नाम परमपुरुषमेव चिन्तयति, अतः परमपुरुषः एव एतस्मिन् सर्वदा भवति। नाम परमपुरुषः एव एतस्मिन् अस्ति इति चेत् स्वस्य तस्य च कोऽपि भेदः एव न भवति। शाश्वतम् इदमेव प्रतिष्ठास्थानं, शाश्वतम् इदमेव धर्मस्य सुखस्य एकान्तिकस्य स्थानम् इत्यादिरूपेण च मुक्तविषये एव एतद्वाक्यं निखिलमपि आगतम्। अतः एषः मुक्तः तत्समानगुणकः एव भवति। तत्सदृश जगन्नियमनादि कर्तृत्वं तु एतस्मिन् न भवति इत्यभिप्रायः। तदेव पुनः सूत्रयित्वा निश्चित्य अवधारयति भोगमात्रसाम्यलिङ्गाच्च इति। भोगे एव परमपुरुषेण सह एतस्य मुक्तस्य समानता। एषः मुक्तः परमपुरुषः एव तु
न भवत्येव इत्यभिप्रायः। तदेव स्पष्टयति श्रुतिः। सोऽश्नुते सर्वान् कामान् सह ब्रह्मणा विपश्चिता इति मुक्तस्य ब्रह्मानुभवभोगमात्रवचनात् ब्रह्मानुभवे एव एषः पूर्णरूपेण मग्नः भवति। तत्तादृशं भोगमेव एषः प्राप्नोति। अतः ब्रह्मसुखसमानः एषः भवति। ब्रह्मसाम्यलिङ्गात् ब्रह्मसमानतायाः प्रतिपादकलिङ्गात् हेतोः दर्शनात् जगद्व्यापारवर्जम् इदम् इति निश्चीयते इति स्पष्टरूपेण उपपाद्यते इत्यभिप्रायः। इति जगद्व्यापारवर्जादिकरणम् अत्र पूर्णतां प्राप्नोति। जगद्व्यापारवर्जं प्रकरणात् सन्निहितत्वाच्च प्रत्यक्षोपदेशार्ज्येन्नाधिकारिकमण्डलस्थोक्तेः विकारावर्ति च तथा हि स्थितिमाह दर्शयतश्चैवं प्रत्यक्षानुमाने भोगमात्रसाम्यलिङ्गाच्च इति। तदग्रे यदि नियन्तृत्वं परस्यैव तर्हि स्वतन्त्रत्वेन मुक्तः परः कदाचित् पुनरावर्तयिष्यति। यदि परमपुरुषेण सह एवं समानः एषः परमपुरुषः तु स्वतन्त्रः इति चेत् तन्नियमने एव एषः मुक्तः भवति। तर्हि परमपुरुषः यदि नेच्छति तर्हि कदाचित् एषः पुनरपि एतत् मानवलोकमेव आगच्छेत्। एतस्य प्रति आवर्तनं भवेत्। यतोहि परमपुरुषनियमने भवति। नियन्तुः एव अधिकारः, परमपुरुषः नियन्ता, अतः अधिकारः। यदि सः इच्छति तर्हि एषः पुनः संसारमण्डलम् आगच्छेद्वा इति कदाचित् आशङ्का स्यात्। अतः वदति कदाचित् पुनरावर्तयिष्यति इत्येवं रूपेण आशङ्कायां सत्यां भवति। अनावृत्तिः कुतः? शब्दात्। आवृत्तिर्नास्त्येव कुतः? शब्दात्। एवं रूपेण श्रुतेः दर्शनात् अस्य मुक्तस्य अनावृत्तिः, अनागमनं, प्रत्यागमनं नास्ति। परमपुरुषलोकात् सः एषः भोगलोकात् परमपुरुषलोकात् प्रत्यावर्तितो न भवति। कुतः? यतो वा इमानि भूतानि जायन्ते सोकामयत बहुस्यां प्रजायेय यः पृथिवीमन्तरोऽयमेति आत्मानमन्तरोऽयमेति इति शब्दात् परमपुरुषस्य स्रष्टृत्वं नियन्तृत्वं च अवगम्यते। तत्तु स्पष्टं। सः सृजति, सः नियमनं करोति। इति शब्दात् परमपुरुषस्य स्रष्टृत्वं नियन्तृत्वं च अवगम्यते। एवञ्च तद्वदेव यथा स्रष्टृत्वं नियन्तृत्वं श्रुतौ प्रोक्तम्, अतः प्रमाणं तद्वदेव श्रुतौ एव एतस्य प्रतिपद्यमानाः पुनर्मानवमावर्तन्ते। एतेन नाम अर्चिरादिगत्या परमपुरुषं प्राप्ताः, अर्चिरादिमार्गेण परमपुरुषं प्रतिपद्यमानाः इमम् इति इदमः प्रत्यक्षगतं प्रत्यक्षरूपेण परिदृश्यमान संसारलोकः यो वर्तते तं लोकं मानवलोकम् आवर्तं वारं वारं न आवर्तन्ते, न आगच्छन्ति। सकल्वेवं वर्तयन्यावदायुषं पुनरपि तत्र छान्दोग्योपनिषदि यावदायुषं ब्रह्मलोकमभिसम्पद्यते न च पुनरावर्तते इत्येवं रूपेण पुनरावृत्त्यभावः एव अत्र स्पष्टरूपेण श्रुतौ अभिहितः। स्मृतौ अपि उच्यते भगवद्गीतायां मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते इति भगवान् श्रीकृष्णः स्वतः एव उपपादयति। हे अर्जुन, माम् उपेत्य मां प्राप्य त्वत्कृते तु पुनर्जन्म नास्त्येव इत्येवं रूपेण स्पष्टयति। नाप्नुवन्ति महात्मानः संसिद्धिं परमाङ्गताः। परमसंसिद्धिं गताः ये परं महात्मानः वर्तन्ते, परमपुरुषं प्राप्ताः वर्तन्ते, ते पुनः इदं मानवलोकं न आप्नुवन्ति। आब्रह्मभुवनाल्लोकाः पुनरावर्तिनोऽर्जुन। हे अर्जुन, आब्रह्मभुवनाः नाम सत्यलोकादारभ्य
एतद् अतलवितलादिपर्यन्तं विद्यमानाः लोकाः तल्लोके विद्यमानाः सर्वेपि वारं वारम् इदं लोकम् आगच्छन्ति भुवनाल्लोकाः पुनरावर्तिनाः मामुपेत्य तु मम साधर्म्यमागताः ये भवन्ति ते तु सर्गेऽपि नोपजायन्ते मामुपेत्य तु पुनर्जन्म न विद्यते इदं मद्विषयकं स्पष्टं ज्ञानम् उपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि यदा पुनः पुनः सृष्ट्यादिकं भवति तदानीमपि पुनः एते न उपजायन्ते सृष्टिं न प्राप्नुवन्ति सृष्टिरेव नास्ति चेत् प्रलयः सर्वथा न भवति प्रलयोऽपि नास्ति सृष्टिरपि नास्ति इति चेत् एतस्मिन् लोके भूत्वा व्यथादिकं तु दुःखादिकं तु सर्वथा नानुभवन्त्येव इत्यभिप्रायः अतः प्रलये न व्यथन्ति च इति शब्दात् एव एनं कदाचिदपि न आवर्तयति एनं मुक्तं परमपुरुषः कदाचिदपि न आवर्तयति इत्यवगम्यते तत्र अनावृत्तिशब्दादि इति द्विवारं किमर्थम् इति चेत् शास्त्रपरिसमाप्तिद्योतनार्थम् अध्यायपरिसमाप्तिद्योतनार्थं पादपरिसमाप्तिद्योतनार्थम् इत्येवं रूपेण अवगन्तव्यम् एवञ्च आवृत्तिः सर्वथा न भवति इत्येतत् दृढयितुमपि अत्र द्विवारम् उक्तं पुनरावृत्तिः अभूत् इत्यपि वक्तुं शक्यते इति सूत्र आवृत्तिस्तु शास्त्रपरिसमाप्तिं द्योतयति इति सर्वं समञ्जसं सर्वम् अनेनैव समीचीनं भवति अवगतं भवति इति जगद्व्यापारवर्जाधिकरणम् इति श्रीभगवद्रामानुजविरचिते वेदान्तदीपे चतुर्थस्याध्यायस्य चतुर्थपादः समाप्तश्चतुर्थोऽध्यायः शास्त्रञ्च परिसमाप्तं श्रीमते रामानुजाय नमः अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः श्रियः कान्तो नन्दो वरगुणगणैकास्पदवपुः तथा शेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो न त्यजन्दृशामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे प्रणम्य शिरसाचार्यं स्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थप्रकाश्यते श्रीमते रामानुजाय नमः।